ॐ अथ कीलकम्। ॐ अस्यास्त्रे कीलकमन्त्रस्य शिवऋषिः अनुष्टोक्षन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्याचक्षुषे श्रेयाः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयानमन्त्राणामभिकीलकम् सोऽपि क्षेमं वाप्नोति सततं जाप्या तत्परः। सिद्ध्यत्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदप्यविद्यते विना जाप्येन सिद्ध्येत् सर्वमुच्चाटनादिकम्। समग्राण्यपि सिद्ध्यन्ति लोकसङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस्य तां यथा वह्नियन्त्रणाम् सोऽपि क्षेमं वाप्नोति सर्वमेव न संशयः। कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहिताः ददाते प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां नित्यं जपति संस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्याटतस्तस्य भयं पापी ह जायते नापमृत्युं वसंयाति मृतो मोक्षं वाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीतन कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यामिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः। ॐ अथ श्रीसत्यकामः श्रीदेव्याः कीलकस्तोत्रम्।